नमस्कारः। भवतां सर्वेषाम् अन्तेवासिनाम् अस्मिन् रघुवंशस्य प्रथमसर्गस्य षष्ठे पाठे भूयो भूयः स्वागतम् अभिनन्दनं च। युष्माभिः पूर्वस्मिन् पाठे पठितं यद् राजा दिलीपः तस्य पत्नी सुदक्षिणा च गुरोः वसिष्ठस्य आश्रमं प्रति गच्छतः तत्र तावपि द्वौ तत्र प्राप्तवन्तौ। पुनः गुरुः वसिष्ठः तं दिलीपं स्वागतं चकार। पुनः दिलीपस्य हृदये या चिंता आसीत् सा चिंता आसीत् पुत्रप्राप्तिः विषयिणी चिंता। सुदक्षिणा सन्तानहीना आसीत्, तस्याः सन्तानाभावात् सा एव चिंता दिलीपस्य आसीत्। तां चिंतां राजा दिलीपः गुरुं वसिष्ठं निवेदितवान् इति युष्माभिः तत्र पूर्वस्मिन् पाठे पठितम्। अस्मिन् पाठे ये अस्माकं पाठनीयाः विषयाः वर्तन्ते तत्र आदौ तावत् राज्ञो दिलीपस्य चिन्ता, पुत्रस्य महिमावर्णनं, दिलीपस्य सन्तानप्रतिबन्धकारणज्ञानं, सन्तानप्रतिबन्धकारणस्य दिलीपाय कथनं, दिलीपाय कामधेनुद्वारा शापप्रदानवर्णनम्, एवं पूज्यपूजा व्यतिक्रमवर्णनम्, अनन्तरं कामधेनु पातालगमनवर्णनम्, अनन्तरं नन्दिनी सपर्यावर्णनम्, अन्ते च उपसंहारः। आदौ तावत् अस्माकं दिलीपस्य हृदये या चिंता अस्ति पुत्रविषयिणी, तामेव चिंतां प्रकटयितुं सः प्रयतते। कथं तस्य हृदये चिंता अस्ति इति वयम् इदानीं पश्यामः। नूनां मत्तः परं वंशः पिण्डविच्छेददर्शिनः न प्रकामभुजश्राद्धे स्वधारा संग्रह तत्परः। अस्य भावार्थः पुत्राभावान् मदनन्तरं पिण्डविच्छेदं विचारयन्तः मत्पितरः स्वधा संग्रह संलग्नाः पर्याप्तं न खादन्ति। अस्माकं भारतीया परंपरा वर्तते, पितरः इतः यदि किंचित् दीयते, इतः किंचित् भोजनं दीयते, पितरः तं भोजनं खादन्ति। कथं खादन्ति? स्वाहा इत्यादि माध्यमेन। वस्तुतः स्वाहा वर्तते अग्नेः मुखं, तं मुखम् आधारीकृत्य ते पितरः तत्र भोजनं कुर्वन्ति। राजा दिलीपः कथयति गुरुं वसिष्ठं प्रति, पुत्राभावात् पिण्डविच्छेदः वर्तते, पिण्डविच्छेदं विचारयन्तः ये मम पितरः सन्ति ते पितरः केवलं स्वधा संग्रह संलग्नाः सन्ति, तस्मात् मम पुत्रः नास्ति, तस्मात् ते पर्याप्तं न खादन्ति। यतोहि भारतीया इयं परंपरा पुत्रः एव पितुः श्राद्धादिकं कर्म आचरति, पुत्रः एव पितुः तत्सर्वं संस्कारादिकं करोति, तेनैव पितरः प्रसन्नाः भवन्ति इति अस्माकं काचित् भारतीया परंपरा। तां परंपराम् अनुसर्तुं, तां परंपरां सम्यक्तया पालयितुं पुत्रस्य आवश्यकता वर्तते। अतः दिलीपः गुरुं वसिष्ठं प्रति कथयति, मत्परं दुर्लभं मत्वा नूनमावर्जितं मया पयः पूर्वै
स्वनिश्वासैः कवोष्णम् उपभुज्यते। अस्य श्लोकस्य अयं भावार्थः मदनन्तरं पुत्राभावात् इदानीं मद्दत्तं वारि पितृजनैः निजदुःखनिश्वासैः ईषद् उष्णीकृतं पीयते अत्र न सन्देहः। अस्य श्लोकस्य अयं भावार्थः किमस्ति? मे पुत्रः नास्ति, पुत्राभावात् मद्दत्तं वारी जलं पितृजनैः निजदुःखनिश्वासैः उष्णीकृतं पीयते। मद्दत्तं यद्वारी वर्तते, मद्दत्तं यज्जलम् अस्ति, तज्जलम् अस्माकं पितृजनैः निजदुःखसन्तप्तैः निःश्वासैः किञ्चित् उष्णीकृतं पीयते। मम दत्तं वारी, मम दत्तं जलम् उष्णीकृतमस्ति, यतोहि पुत्रः नास्ति। अहं यत् यत् ददामि तत्सर्वमपि उष्णीकृतं वर्तते, तत्सर्वमपि दुःखरूपेण उष्णीकृतमस्ति। अतः तम् उष्णीकृतं जलं ते सर्वेपि पीयन्ते। अतः अत्र नास्ति कश्चन सन्देहः। अतः पुत्र अभावात् मे पितरः तेपि दुःखिताः सन्ति, मे पितरः अपि दुःखिनः सन्ति इति सर्वम् अपि निवेदितवान् राजा दिलीपः गुरुं वसिष्ठं प्रति। सोऽहं विद्याविशुद्धात्मा प्रजालोपनिमीलितः प्रकाशश्चाप्रकाशश्च लोकालोकैवाचलः। अस्य श्लोकस्य अयं भावार्थः यज्ञादिना देव ऋण विमोचनात् प्रसन्नचेताः तथा पुत्राभावेन पितृऋण विमोचनान् मलिनचेतश्च अहं लोकालोकपर्वत इव भवामि। राजा दिलीपः गुरुं वसिष्ठं प्रति कथयति, अहं यज्ञादिकं सर्वाणि कर्माणि आचरामि, सर्वं मया क्रियते, सर्वं यज्ञादिकं कर्म मया क्रियते। तेन यज्ञेन देवऋणं ऋषिऋणो च विमुक्तिः भवति, देवऋणस्य विमुक्तिः भवति, ऋषिऋणस्य विमुक्तिः भवति। तस्मात् सर्वेपि देवाः प्रसन्नचेताः सन्ति। परञ्च पुत्राभावेन पितृऋणात् मम मुक्तिः नास्ति, यतोहि यः पुत्रः भवति स एव पितरं तारयति। अतः पितृऋणात् यदि कोऽपि विमुक्तिम् इच्छति तदा पुत्रः स्यात्। अतः मम पुत्रः नास्ति, तस्मात् पितृऋणात् अहं कथं विमुक्तो भवामि? मम स्थितिः तु एतादृशी वर्तते यथा कश्चन लोकालोकपर्वतः अस्ति। स च पर्वतः, तस्य पर्वतः एकतः अन्धकारः भवति, अपरतः प्रकाशः भवति। तस्य पर्वतस्य एकस्यां दिशि अन्धकारः, अपरस्यां च दिशि वर्तते प्रकाशः। तद्वत् जीवनस्य यत् मम भागः अस्ति, जीवनस्य यः भागः मम वर्तते, तस्मिन् भागे एकस्मिन् पक्षे अन्धकारः अस्ति, एकस्मिन् पक्षे च प्रकाशः वर्तते। अन्धकारः नाम पुत्राभावात् अन्धकारः अस्ति, प्रकाशो नाम अहं यज्ञादिकं कर्म सततं निरन्तरम् अहम् आचरामि, तस्मात् तत्र प्रकाशः वर्तते। मम स्थितिः तु लोकालोकपर्वत इव इदानीं वर्तते इति सर्वं निवेदितवान् गुरुं वसिष्ठं प्रति राजा दिलीपः। लोकान्तरसुखं पुण्यं तपोदानसमुद्भवं संततिः शुद्धवं स्याहि परन्नेह च शर्मणे। अस्य श्लोकस्य अयं भावार्थः यत् पुण्यं तपसा दानेन च संपद्यते तत् केवलं परलोकसुखावहमेव भवति, किन्तु शुद्धवंशोत्पन्नः पुत्रस्तु परलोके अस्मिन् लोके च सुखवहो भवति। राजा दिलीपः वसिष्ठं प्रति कथयति, यद्वस्तु पुण्यं तपसा दानेन च संपद्यते, पुण्यं तु तपसा
दानेन च संपद्यते, पुण्यम अवाप्यते। कथम अवाप्यते? तपसा अवाप्यते, दानेन च पुण्यम अवाप्यते। यथा यथा तपश्चर्या क्रियते तथैव तथैव पुण्यमपि प्राप्यते, यथा यथा दानं क्रियते तथैव तथैव पुण्यमपि प्राप्यते। परन्तु एतत् सर्वं पुण्यं परलोकसुखाय एव भवति, परलोके एव सुखम् अनेन पुण्येन जायते। किन्तु यः शुद्धवंशोत्पन्नः पुत्रः भवति स च पुत्रस्तु परलोके अपि तारयति, अस्मिन् लोके अपि तारयति। परलोके अपि सुखावह भवति, अस्मिन् लोके अपि स च पुत्रः सुखावह भवति। अत्र नास्ति संशितिः, नास्ति कश्चन सन्देहलवः वर्तते। अतः पुत्रः परम आवश्यकः वर्तते इति सर्वं राजा दिलीपः निवेदितवान् गुरुं वसिष्ठं प्रति। एतादृशी एव चिन्ता मम हृदये अस्ति, यतोहि मम पुत्रः नास्ति, तस्मात् पुत्रः स्यात्, कथं पुत्रः भवेत् इति मम भावना वर्तते। सा च भावना कथं भवन्तः पूरयिष्यन्ति इति अहम् आशासे। तया हीनं विधातर्मां कथं पश्यन्न दूयसे, सिक्तं स्वयमिव स्नेहात् वन्ध्यमाश्रमवृक्षकम्। अस्य श्लोकस्य अयं भावार्थः, हे विधातः, यथा जलसेकेन संवर्धितो वृक्षः फलरहित चेत् स्यात् तर्हि शोचनीयो भवति, तथैव स्वकृपा संवर्धितमपि मां पुत्रहीनं दृष्ट्वा भवान् कथं न दुःखी भवति। राजा दिलीपः वसिष्ठं प्रति कथयति, हे विधातः, हे भाग्यकर्तारः, यथा जलसेकेन जलसेचनेन संवर्धितः वृक्षः फलरहितः स्यात्, निरन्तरं जलसेचनं भवति, निरन्तरं जलसेचनेनापि कश्चन वृक्षः संवर्धितः, कश्चन वृक्षः पुष्पितः, पल्लवितः, परञ्च तस्मिन् वृक्षे फलानि न भवन्ति, तस्मिन् वृक्षे फलानि न सन्ति। सेचनीयः वृक्षः, संवर्धितश्च वृक्षः फलरहितः यदि कदाचित् स्यात् तर्हि स च वृक्षः बहु शोचनीयो भवति। समाजे तस्य वृक्षस्य आदरः न भवति, यतोहि जनाः एवमेव पश्यन्ति, अरे अयं तु वृक्षः फलरहितः अस्ति, तस्मात् किमर्थम् अस्माभिः अयं वृक्षः सेवनीयः। तथैव स्वकृपा संवर्धितमपि मां भवतां कृपया अहं संवर्धितोऽस्मि, भवतां कृपया सर्वं मम पार्श्वे वर्तते, परन्तु मां पुत्रहीनं दृष्ट्वा भवान् किमर्थं दुःखी न भवति, भवान् किमर्थं दुःखं नानुभवति। भवती अपि दुःखं स्यात्, यतोहि अहं पुत्रहीनो अस्मि, तस्मात् भवती अपि दुःखं स्यात् इति भावना मम वर्तते। मम हृदयस्य इयं भावना अस्ति, सद्य एव पुत्रो युतो अहं कदाचित् भवेयम्। असह्यपीडं भवन् नृणमन्त्यम् अवेहि मे, अरुन्तुदमिवालानम् अनिर्वाणस्य दन्तिनः। अस्य श्लोकस्य अयं भावार्थः, हे भगवन्, मम इदानीं पैतृकं ऋणं तथा सोढुम् अशक्यं वर्तते। यथा स्नानक्रियाशून्यस्य गजस्य मर्मव्यथाजनको बन्धनस्तम्भः। अस्य श्लोकस्य अयं भावार्थः, अहं पैतृकं ऋणं सोढुं सर्वथा अशक्योऽहम्। इदानीं देवऋणस्य चर्चा जाता, ऋषिऋणस्य चर्चा जाता। अहं यज्ञादिकं कर्म निरन्तरम् अहं करोमि, तस्मात् मम पार्श्वे देवऋणम् अपि, मम पार्श्वे तत्र ऋषिऋणमपि वर्तते। अहं देवऋणात् अपि मुक्तो भवामि, अहं ऋषिऋणात् अपि मुक्तो भवामि, परन्तु पुत्रः नास्ति, तस्मात् अहं यद् पैतृकऋणं वर्तते तस्मात् पैतृकऋणात् अहं कथं मुक्तो भवामि इति हृदये इति मनसि चिन्ता वर्तते। मम एतादृशी स्थितिः इदानीं जाता अस्ति, यथा कश्चित् गजः अस्ति, स च गजः स्नानक्रियाशून्यः वर्तते।
अतः स्नानक्रिया शून्यस्य गजस्य यः बन्धनस्तम्भः अस्ति तं स्तम्भं दृष्ट्वा स गजः मर्मव्यथा जनकं तं बन्धनस्तम्भं मन्यते। स च बन्धनस्तम्भः मर्मव्यथा जनकः तस्य कृते वर्तते, कस्यापि गजस्य कृते। अतः मम स्थितिः अपि एतादृशी वर्तते। अहं गजवतैव वर्तते। सर्वं मम मर्मव्यथाजनकः एव। इदानीं सर्वत्रैव सर्वं मया सर्वं तदेव दृश्यते इति अस्य श्लोकस्य अभिप्रायः। तस्मान्मुच्ये यथा तात संविधातुं तथार्हसि इक्ष्वाकूणां दुरापर्थे त्वदधीना हि सिद्धयः। अस्य श्लोकस्य अयं भावार्थः, हे गुरु, तस्माद् यथाहं पैतृकऋणान् मुक्तो भवामि तथा उपायं कुरु। यतः इक्ष्वाकुवंशीयानां राज्ञां दुष्कराणामपि कार्याणां सिद्धयः तद् आयत्ताः सन्ति। राजा दिलीपः गुरुं वसिष्ठं प्रति कथयति, हे गुरु, अहं यथा पैतृकऋणात् मुक्तो भवामि तत् उपायं भवान् कुरु, तत् उपायं भवान् करोतु। यतोहि ये इक्ष्वाकुवंशीयाः राजानः सन्ति तेषां सर्वेषां राज्ञां दुष्कराणामपि कार्याणां सिद्धयः सर्वं भवदधीनः एव वर्तन्ते। सर्वासां कामानां सर्वाः सिद्धयः इक्ष्वाकुवंशीयानां राज्ञां भवद् अधीनाः एव सन्ति। अतः भवतामेव तत्र आशीर्वादेन वयं सर्वेपि राजानः इक्ष्वाकुवंशीयाः किमपि अवश्यमेव प्राप्नुमः इति अस्य श्लोकस्य भावार्थः। इति विज्ञापितो राज्ञा ध्यानस्तिमितलोचनः क्षणमात्रं ऋषिस्तस्थौ सुप्तमीनैव हृदः। दिलीपप्रार्थनानन्तरं तत्कारणं ज्ञातुं वसिष्ठः नेत्रनिमीलनेन समाधौ क्षणमात्रं सुप्तमीनतया निस्तरङ्गः सरोवरः इव निश्चलो बभूव। अस्य श्लोकस्य अयम् अभिप्रायः दिलीपस्य प्रार्थना श्रुता आचार्येण गुरुणा वसिष्ठेन। प्रार्थनानन्तरं तत्कारणं ज्ञातुं वसिष्ठः समाधिस्थः जातः। अनन्तरं क्षणमात्रे एव सः कथं समाधिष्ठवान् आसीत्, यथा कस्मिंश्चित् सरोवरे निस्तरङ्गाः भवन्ति तत्र एवं प्रतिभाति यत् सर्वेपि मीनाः सुप्ताः जाताः। तस्मात् निस्तरङ्गः सरोवरः जातः। तथैव निश्चलः गुरुवसिष्ठः अभूत् समाधिना। सोपश्यत् प्रणिधानेन सन्ततेः स्तम्भकारणं भावितात्मा भूर्भर्तुरथैनं प्रत्यबोधयत्। अस्य भावार्थः, वसिष्ठः समाधिना दिलीपस्य सन्तानाभावरूपं कारणं ज्ञात्वा दिलीपाय अवोचत्। गुरुवसिष्ठः समाधिरतः आसीत्। समाधिना अनन्तरं सः गुरुः वसिष्ठः दिलीपस्य सन्तानाभावरूपं कारणं सर्वं ज्ञात्वा दिलीपाय इदम् अवोचत्। इदं दिलीपाय गुरुवसिष्ठः कथितवान्। किं कथितवान् इति वयम् अग्रिमश्लोके पश्यामः। पुरा शक्रमुपस्थाय तवोर्वीं प्रति यास्यतः आसीत् कल्पतरुच्छायाम् आश्रिता सुरभिपथिः। अस्य भावार्थः, पुरा कदाचित् त्वं शक्रभवनान् मृत्युलोकम् आगच्छन्नासीः। मार्गे च कल्पवृक्षस्य अधः कामधेनुः स्थिता आसीत्। अस्य श्लोकस्य अयम् अभिप्रायः, कस्मिंश्चित् काले भवान् शक्रभवनात् इन्द्रभवनात् आगतः आसीत्। कुत्र आगतः आसीत्? मृत्युलोकपर्यन्तम् आगतः आसीत्। मार्गे कल्पवृक्षस्य छायायाम् अधः कामधेनुः सुरभिः, कामधेनु गौः
तत्र स्थिता आसीत्। अवजानासि मां यस्मादतस्तेन भविष्यति गत्प्रसूतिम् अनाराध्यः प्रजेति त्वां शशापसा। अस्य श्लोकस्य भावार्थः येन कारणेन मम कामधेनोः तिरस्कारं करोषि अनेन कारणेन मम सन्ततेः आराधनां विना त्वां सन्ततिः न भविष्यसि इति कामधेनुः राजा दिलीपं शापं ददौ। अस्य अयम् अभिप्रायः यदा दिलीपः शक्रभवनात् मृत्युलोकं प्रति आगच्छन् आसीत् तदा मार्गे कामधेनुः मिलिता। तस्याः कामधेनोः प्रदक्षिणा इत्यादीम् अभिवादन इत्यादिकं सः दिलीपः किमपि न कृतं। तस्मात् कामधेनोः तिरस्कारः जातः। अनेन तिरस्कारेण कामधेनु रुष्टा अभवत्। रुष्टानन्तरं सा कामधेनु इदम् उवाच मम सन्ततेः आराधनां विना त्वां सन्ततिः कदापि न भविष्यति। अतः कामधेनुः राजा दिलीपं शापम् इदं ददौ। सशापो न त्वया राजन् न च सारथिना श्रुतः न दत्याकाशगङ्गायाः स्रोतस्युद्दामदिग्गजे। अस्य भावार्थः हे राजन्, कामधेन्वा प्रदत्तः शशापः त्वया तव सारथिना वा न श्रुतः। यतः सुननद्या उत्कटे प्रवाहे मज्जतां दिग्नागानां महान् कलकलः आसीत्। अस्य श्लोकस्य अयम् अभिप्रायः गुरुः वसिष्ठः दिलीपं प्रति कथयति, हे राजन्, कामधेन्वा प्रदत्तः शशापः त्वया न श्रुतः, तव सारथिना अपि न श्रुतः। किमर्थं न श्रुतः? यतो हि तस्मिन् समये तस्मिन् काले तत्र सुनद्याः उत्कटः कश्चन प्रवाहः आसीत्। तस्मिन् उत्कटे प्रवाहे दिङ्नागानां महान् कलकलः आसीत्। तेन कलकलशब्देन भवतापि न श्रुतः, तव सारथिना अपि तस्य शापविषयिणी चर्चा न श्रुता। ईप्सितं तदवज्ञानाद् विद्धि सार्गलमात्मनः प्रतिबध्नाति हि श्रेय पूज्यपूजा व्यतिक्रमः। अस्य अयं भावार्थः अतः कामधेनोः अनादरात् तव सन्तानप्रतिबन्धो जातः। पूजाहाराणां पूजाभावः कल्याणस्य प्रतिबन्धो भवति। अस्य अयम् अभिप्रायः कामधेनोः अनादरः त्वया कृतः, कामधेनोः आदरः त्वया न कृतः, तस्याः अनादरः कृतः। अतः सन्तानप्रतिबन्धो जातः। सन्तान प्रतिबन्धकारणम् इदमेव वर्तते। यतो हि पूजार्हाणां पूजाभावः कल्याणस्य प्रतिबन्धो जायते। ये पूज्याः सन्ति तेषां यदि पूजा न क्रियते अस्माभिः तथा कल्याणस्य प्राप्तिर्न भवति। कल्याणे प्रतिबन्धः कश्चन जायते। अतः ये पूजार्हाः सन्ति तेषां पूजार्हाणाम् अस्माभिः पूजा अवश्यमेव कर्तव्या। येन किं भवति? कल्याणस्य सिद्धिर्भवति। कल्याणस्य मार्गः इतोपि प्रशस्ततरः भवति। इतोपि प्रशस्ततमः कल्याणस्य मार्गः जायते। हविषे दीर्घसत्रस्य सा चेदानीं प्रचेतसः भुजङ्गपिहितद्वारं पातालम् अधितिष्ठति। अस्य अयं भावार्थः तर्हि सा कामधेनुः कुत्र वर्तते इति दिलीपः पृष्टवान् गुरुं वसिष्ठं प्रति। तर्हि गुरुवसिष्ठः उत्तरयति दिलीपं, सा कामधेनुः इदानीं चिरकालसाध्यं यागं कुर्वतः वरुणस्य भवने दधियाज्यात् हविः सम्प्रदानाय पातालं गता आस्ते, यस्य मार्गः सर्पः अवरुद्धो वर्तते। अस्य अयम् अभिप्रायः श्लोकस्य। सा कामधेनुः इदानीं वरुणस्य यागे गतवती अस्ति। किमर्थं गतवती? दधि हविः सम्पादनाय सा पातालं गतवती अस्ति। अतः पातालस्य यः मार्गः अस्ति स च मार्गः सर्पैः अवरुद्धः अस्ति। अतः भवतापि तत्र न गन्तव्यं वर्तते।
यतो हि सर्पः स च मार्गः अवरुद्धः अस्ति, अतः कामधेनुः अपि तत्र अस्ति, अतः एकं कार्यं कुरु त्वं, किमस्ति तत् कार्यं, किमस्ति तस्य समाधानम् इति गुरुः वसिष्ठः पुनः ब्रवीति। सुतां तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीकः प्रीता कामधुगाहि सा। गुरुवशिष्ठः कथयति राजानं दिलीपं प्रति, इदानीं त्वं कामधेनुसुतां नन्दिनीं तत्प्रतिनिधिं कृत्वा शुद्धो भूत्वा सभार्यः संसेवस्व, यतः सा प्रसन्ना सती मनोरथपूरिका भवति। गुरुवशिष्ठः कथयति राजानं दिलीपं प्रति, इदानीं सा तु कामधेनु पातालतले वर्तते, सा तु कदाचिदपि न आगच्छति, अतः कामधेनुसुता काचित् वर्तते, तस्या नाम अस्ति नन्दिनी। तां नन्दिनीं प्रतिनिधिं कृत्वा शुद्धो भूत्वा सदक्षिणया सह सभार्यः त्वं तस्याः नन्दिन्याः सेवां कुरु, यतो हि यदि कदाचित् सा प्रसन्ना भवति तदा सा नन्दिनी भवतां मनोरथपूरिका अवश्यमेव भविष्यति, नास्ति कश्चन अत्र सन्देहलवः, यतो हि सा नन्दिनी मनोरथपूरिका वर्तते, सर्वानपि मनोरथान् सा पूरयति इति निश्चप्रचम्। इति वादिन एवास्य होतुराहूति साधनम् अनिन्द्या नन्दिनी नाम धेनुवाव्रते वनात्। एवं तत्र सद्य एव सा धेनुः कथयतः वसिष्ठस्य यज्ञे दधि आद्यादि साधनभूता कामधेनुसुता नन्दिनी वनात् प्रत्याजगाम। अस्य अयं भावार्थः। एवं तस्मिन्नेव क्षणे वसिष्ठस्य यज्ञे सा कामधेनुसुता नन्दिनी वनात् आगता आसीत्, वनात् आगच्छन्ती वर्तते, एवं सा नन्दिनी अस्ति। अस्य पाठस्य अयम् उपसंहारः। सन्तानप्रतिबन्धकारणम् उक्त्वा गुरुवशिष्ठः कामधेनुद्वारा प्रदत्तशापविषयं बोधयति दिलीपमिति युष्माभिः अत्र पठितम् अस्ति। एवमेव सा कामधेनुः पातालं गतवती, तदर्थं नन्दिन्याः सपर्या भवता करणीया इत्यपि वसिष्ठः उक्तवान् इत्यपि युष्माभिः अस्मिन् पाठे पठितम्। अग्रिमे च पाठे वयं नन्दिन्याः सौन्दर्यं कीदृशं वर्तते, नन्दिन्याः सेवा कथं दिलीपः करोति, नन्दिन्याः सेवा दिलीपः कथम् आचरति, सुदक्षिणया सह सुदक्षिणापि कथं नन्दिनी सेवां कुर्यात् इति वसिष्ठः राजा दिलीपं बोधयति इति सर्वम् अग्रिमे पाठे वयं पठिष्यामः। भवतु तावत् शुभं मङ्गलं। धन्यवादः।